षट्पञ्च नाम दत्तस्तोत्रं दीर्घस्मश्रुं महायोगं जटिलं सकमण्डलम् आत्मानमात्मानं सम्यक् पश्यन्तं सुसमाधीनं तिष्ठन्तं योगनं सर्वं दत्तात्रेयाय सनातनं वासुदेवं विशालाक्षं योगानन्दं विचिन्तयेत् अत्रिभु अनसूये यो हरि विजय वातृको अनुजः दुर्वासो अग्रजः कृष्णो अवधूतः कपिलाग्रजः कृतादिमो वेदबोधो वेदप्रवर्तकः कार्तिवीरप्रियसिद्धो निस्संसारो जितेन्द्रियः बाललीलो जटिमत्तो बाहुदात्मा कुटीचकः हंस परमहंसाग्रह चर्वाक मतभञ्जनः नास्तिकाचार मधुनो बौद्ध राधान्तनाशनः मधुमांसादिसन्तुष्टस्तपोवृद्धो द्विजोत्तमः भस्मश्चिन्न स्मातृगामि कट्वाङ्गी योगपट्टपुरु त्रिशक्ति सत्रिशक्तात्मा पीतांबर विराजितः दीर्घस्मश्रु दीर्घनखो वेत्र पाणी सन्मुखः जम्बू अनघो दत्त फलयो वज्रकुण्डलमण्डितः क्षणक्षणे रूपभेद देशभेद सभक्ता वाक्कोल्हापुर जपासक्तः काशी स्नानपरायणः महुर्वासी सहस्सायी नादब्रह्मैक निष्ठितः मृदङ्गवीणारसिक त्रिपुरान्तक संस्कृतः ज्ञानोपदेशनिरतो दत्तात्रेयो दिगम्बरः षट्पञ्चाशतिकं नाम दत्तात्रेयस्य योगिनः दत्तात्रेयेन कथितं स्वरूपज्ञप्तये स्वयं नामसङ्ख्या समावृत्य पटे शृणुयादपि दत्तात्रेयो दर्शे स्वरूपान्तस्य